मंदातो तुम वाङ्मयः चिन्मयः तुम सच्चिदानन्ददेशितुं प्रत्यक्ष ब्रह्मा चेतुं ज्ञानमयो विज्ञानमयोषे सर्वं जगदिदं तत्यो जायते सर्वं जगदिदं तत्योतिष्ठते सर्वं जगदिदं तैरयमीशति सर्वं जगदिदं तै प्रत्येति त्वं भूमिरापो नरो निलो नवः त्वं चत्वारि वाग्वदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार तृतीयात्मा त्वं योगिनो ध्यान्ति नित्य त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रास्त्वम् इन्द्रास्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमा त्वं भूर्भुवः स्वरूपा ॐ गणातिपूर्वोच्चारि वर्णाति तदनन्तरः परतरः दारेण रुद्रं मनुस्वरूपं गकारः पूर्वरूपम् आकारो मध्यमरूपः अनुस्यारा शान्तिरूपं विद्युद्रूपं नादाशन्धानं शयिता सन्धि शैषा गणेशविद्या निज गायत्री छन्दा